नमो नमः श्रीमात्रे नमः। ओम खं ब्रह्म। अद्य वयं शिशुपालवधमहाकाव्यस्य प्रथमसर्गस्य प्रश्नोत्तरस्य पंचमभागस्य विषये आलोचनां कुर्मः। तर्हि अयान्तु विषयारम्भं करिष्यामः। सुमेरुः कः? हेमाद्रिपर्वतः। श्रीकृष्णः कस्यादेशेन सिंहासनम् उपविशत्? नारदस्य वपुः किं शरीरम्? कार्तस्वरं किं सुवर्णः? भास्वर शब्दस्यार्थः कः? कांतिमान। अंबरम किं वस्त्रम्? ज्वलित सुवर्ण कांति समान वस्त्रम कः अधरत्? श्रीकृष्णः। पीताम्बरः कः? विष्णुः। ताराधिपः कः? चंद्रः। लांछनम् इत्युक्ते किं चिह्नं? छविः का शोभा? कठोर ताराधिप लांछन छविं कः अधरत्? श्रीकृष्णः। वाणवः कः? समुद्राग्निः। जातवेदः कः? अग्निः। शिखा का अग्निज्वाला। अंभः किं जलम। निधिः कः? जलनिधिः। अन्यपक्षे सेवधीः। बाणवजातवेदसा युक्तः कः? श्रीकृष्णः। अंभोनिधि समानः कः? श्रीकृष्णः। अंभोनिधिः कः? समुद्रः। इमाम्भसा निधि अत्र अलंकार कः? उपमा। बाणवाग्नेः पिता कः? भृगुः। रथांगपाणिः कः? श्रीकृष्णः। पटलम् इत्युक्ते किं? समूहः। रोचिः किं? कान्तिः। तुषारमूर्तिः का? नारदः। नक्तम् किं? रात्रिः। अंशुः कः? किरणः। अंशुमान् कः? सूर्यः। ऋषित्विषं कः अधरत्? नारदः। चक्रपाणिः कः? श्रीकृष्णः। नक्तं किं? रात्रि। नक्तांशुः कः? चंद्रः। श्रीकृष्णस्य चक्रस्य नाम किं? सुदर्शन चक्रम्। चक्रायुधः कस्य? आयुध विशेषः भवति? श्रीकृष्णस्य। शुभ्रवर्ण कांति समान कः आसीत्? नारदः। श्याम वर्ण कांति तुल्यः कः? श्रीकृष्णः। चंद्रस्य किरणाः केषाम् अभ्यन्तरे आगच्छन्? पत्राणाम्। सुदर्शन चक्रं कृष्णः कुत्र धरति? हस्ते। प्रफुल्ल शब्दस्यार्थः कः? आनन्दः। कापिच्छः कः? तमाल पुष्पम। अभिषुः का?
रश्मि सप्तच्छदाः कः सप्तपर्ण वृक्ष्याः पांसुः का परागाः अंडु शब्दस्यार्थः कः धवलवर्णाः छुरीत शब्दस्यार्थः कः मिश्रिताः एकवर्णाविवा कौ द्वौ बभूवतु श्रीकृष्ण नारदौ तापिच्छेन सह कविः कं तुलयत् श्रीकृष्णं कौ द्वौ एकवर्णौ अभवतां श्रीकृष्ण नारदौ युगान्तकालः इत्यस्य अर्थः कः प्रलय समयः संहृत शब्दस्यार्थः कः उपसंहृताः यगच्छब्दः कस्मिन् लिंगे अस्ति नपुंसकलिंगे तनुः का शरीरम कैटभद्विष कः विष्णोः प्रलय काले सर्वान् एव जीवान् कः अंतर्भावयति विष्णोः कैटभः कः राक्षसः कैटभ नामक राक्षसस्य शत्रुः कः आसीत् श्रीकृष्णः चतुर्दश भुवनानि कस्य शरीरे तिष्ठन्ति श्रीकृष्णस्य कति अधो भुवनानि सन्ति तानि कानि सप्त अधो भुवनानि सन्ति यथा अतल वितल सुतल तलातल रसातल पाताल महीतल इति कति ऊर्ध्वभुवनानि सन्ति तानि कानि सप्त ऊर्ध्वभुवनानि सन्ति यथा भूः भुवः स्वः माः जनाः तपाः सत्यम् तपोधनस्यागमने कः अत्यन्तम् आनन्दम् अन्वभूत् श्रीकृष्णः मुद इत्यस्यार्थः कः आनन्दः क्षीरसागरे कः शेते भगवान् विष्णोः निदाघ शब्दस्यार्थः कः उष्णः अथवा ग्रीष्म ऋतुः धाम शब्दस्यार्थः कः किरणाः दिधीतिः का किरणाः अद्य एतावत्पर्यन्तं पंचम भागस्य विषये वयम् आलोचनां कृतवन्तः श्वः षष्ठ भागस्य विषये आलोचनां करिष्यामः अतः सर्वेभ्यः धन्यवादाः नमो नमः।